सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वदपरमान् नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरब्रह्मतत्त्वन्नारायणपरः नारायणपरो ध्याता ध्यानं नारायणपरः यच्च किञ्चित् जगत्सर्वं दृश्यते सूर्यदेव अंतर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशंभवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधोनिश्चापदशान्तिनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाते विश्वस्यायतनं महत् सन्ततकं शिराभिस्तुलं वत्याकोशसन्निभौ तस्यान्ते शुश्रुगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्चर्विश्वतोमुखः शोः ग्रभुग्भिपचन्तिष्ठन्नाहारमजरकविः तिर्यगूर्ध्वमदशादा सन्तापयति स्वं देहमापादलमस्तकः तस्य मध्ये वहनिशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्तादिद्भिल्लेके बभास्वरा नीवारुषाभास्यत्वन्योपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिव स हरिश्चेन्द्र सोऽक्षर परमस्वराट् ऋतगं सत्यं परब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः राजाधिराजाय प्रसह्य साहिनी नमो वयं वै श्रवणाय कुर्महे समेखामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदादो स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्व महेश्वरः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्ये च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् गौरीमिमाहि सलिलानि रक्षद्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमे व्योमन् ओं वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् महादेव्ये च विद्महे ब्रह्मपत्ने च धीमहि तन्नो वाणी प्रचोदयात्।